जरा प्रतिज्ञा। अहम प्रतिज्ञा करोमि अहं प्रतिज्ञा करोमि यद् अहम स्वस्य अध्ययन काले यत् अहं स्वस्य अध्ययनकाले शास्त्रार्थं सम्यक् ज्ञात्वा शास्त्रार्थं सम्यक् ज्ञात्वा वैद्यकीय व्यवसाये दक्षः अभवत्। वैद्यकीयव्यवसाये दक्षः अभवत्। अहम दृष्टकर्ता भवितुम् अहं दृष्टकर्ता भवितुं सर्वदा यतिष्ये सर्वदा यतिष्ये सर्वदा शुचिभूत च स्याम्। सर्वदा शुचिभूतः स्याम्। मम सहकारिणां मम सहकारिणां सम्मानम् आदरं च कुर्याम। सम्मानम् आदरं च कुर्याम। यद् विद्या यद्विद्या वितर्क वितर्क विज्ञान विज्ञान स्मृति स्मृति तत्परता क्रियादि गुणेषु तत्परतादिगुणेषु सम्यक् रूपेण सञ्जास्मि। सम्यक् रूपेण सञ्जासि। अहं मदीयं वैद्यकीयं व्यवसायं अहं मदीयं वैद्यकीयव्यवसायं परम सत्यतया परं सत्यतया प्रामाणिकतया प्रामाणिकतया सदसद विवेक बुद्ध्या सदसद्विवेकबुद्ध्या आदर भावेन च कुर्याम। आदरभावेन च कुर्याम। प्रत्यकेन रुग्णेन सह प्रत्येकरूपेण सह मम वर्तनं मानवीय मम वर्तनं मानवीय च आत्मीयं स्यात्। च आत्मीय स्यात्। अहं रुग्णस्य अहं रुग्णस्य व्याधिविषये व्याधिविषये गोपनीयतां पालयेम। गोपनीयतां पालयेम। अहं रुग्णं प्रति अहं रुग्णं प्रति करुणायाः करुणायाः बन्धुतायाः प्रीते च व्यवहारं करिष्यामि। च व्यवहारस्य करिष्यामि। रुग्णस्य चिकित्सां रुग्णस्य चिकित्सां करिष्यामि। एवं भेषजरूपेण एवं भेषजरूपेण स्वकीय साफल्यस्य यशसः स्वकीयसाफल्यस्य विद्यायाश्च विद्यायाश्च प्रयोगं जनकल्याणाय करिष्यामि। प्रयोगजनकल्याणाय करिष्यामि।